नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां हार्दं स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। मुम्बईनगरस्य आज़ाद उद्याने महाराष्ट्रस्य मुख्यमन्त्रीपदस्य शपथं ग्रहीष्यति देवेन्द्र फडणवीसः। पौङ्ग जलबन्धविस्थापितानां परिवाराणां कृते भूमिविनियोगस्य अनुशंसा कृता। समितिः राजस्वमन्त्रिणं प्रति प्रतिवेदनं प्रस्तुतवती। पञ्जाबप्रान्तस्य अमृतसरे स्वर्णमन्दिरस्य मुख्यद्वारे शिरोमणि अकालीदलस्य अध्यक्षस्य सुखबीर सिंहबादलोपरि प्राणघातकम् आक्रमणम् अभवत्। स्वर्णमन्दिरे तस्योपरि गुलिकाप्रहारः कृतः। यद्यपि सः सुरक्षितः अस्ति, प्राप्तवार्तानुसारम् एषा घटना प्रातःकाले 9:30 घटिता। हिमाचलप्रदेशस्य 14 चिकित्सालयेषु दन्तचिकित्सकाः प्राप्ताः। हिमाचलप्रदेश लोकसेवा आयोगस्य अनुशंसानाम् अनुसरणं कृत्वा स्वास्थ्यविभागेन तेषां नियुक्तीनां विषये अधिसूचना प्रसार्य नूतनस्थानेषु स्थापनं कृतम् अस्ति। अंडर-19 इत्येतस्याम् एशिया चषकक्रीडायां भारतेन शारजाह क्रिकेट क्रीडाङ्गणे संयुक्त अरब अमीरातस्य असमूहम् एकदिवसीय अन्ताराष्ट्रिय क्रिकेट क्रीडायां 10 पराजितः। बाङ्ग्लादेशदलेन वेस्ट्इण्डीज़ विरुद्धं 1,100 धावनाङ्कैः विजिता द्वितीया टेस्ट क्रिकेट प्रतिस्पर्धा। तैजुल इस्लाम प्रतिस्पर्धायाः सर्वश्रेष्ठः क्रीडकः चयनितः इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटसङ्केतं himsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।